श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य दक्षिणायणे हेमन्तऋतौ मार्गशीर्षमासे शुक्लपक्षे अद्य एकादश्यां वासराद्वासरस्तु इन्दुवासरे आदिदिवसनक्षत्रे रेवतीनक्षत्रे महानक्षत्रे अनुराधानक्षत्रे वृश्चिकस्थिते श्रीसूर्ये मीनस्थिते चन्द्रे कर्कस्थिते देवगुरौ मीनश्चते शनेषु शेषेषु गृहेषु यथास्थानानि तत्सु व्यतिपातनामयोगे भद्रनामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुषवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणं कार्यसिद्ध्यञ्च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ता सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्।